अहम् अवगतवान् मया प्रेषिते ईमेल् मध्ये अतः अहम् आङ्ग्लभाषायां गन्तुं तथैव लिखितवती. एकवारं पश्यामः. अस्तु. अत्र अनुवादनस्य चर्चा भवति वाट्साप् मध्ये ईमेल् मध्ये च. आमां. तत्र सर्वे न भागीकुर्वन्ति. भवान् अपि तत्र भागीकरोति. अहं भवत्याः किमपि उत्तरं न अहं प्रतिदिनं तत्र कृपया प्रतिदिने पञ्चनिमिषं यावत् समयः आवश्यकः अस्ति चेत् तस्मिन् विषये ददातु. तेन बहु लाभः. बहु लाभः. Tremendous. वाक्यम् एकमेव अस्ति परन्तु तस्य अनुवादनं कथं करणीय तत्र के पर्यायाः सन्ति तस्य विषये चिन्तनं भवति. लेखनविषये तत् अस्ति, अनुवादम् अस्ति, सम्भाषणविषये अपि एकवाक्यं किमपि युक्तिं करोतु. न परन्तु यदि लेखनविषये चिन्तनं भवति चेत् सम्भाषणविषये तस्य एव कीप्स् गेटिङ्ग् बेटर्. आमां. लेखनविषये लेखितुं समये 3 to 4 times ड्रेस् चेञ्ज्. See, when you are writing, you have time to think. When you are speaking, it has to be instantaneous. लेखनस्य अभ्यासेन सम्भाषणकौशल्यमपि वर्धते. Because lot of us speak, but I can hear lot of flaws. Flaws avashyak. Lot of them actually. सम्यक् वा न दोषः वा इति अहं न जानामि, परन्तु भवान् उत्तमं, बहु उत्तमं. परिष्करणं कृत्वा प्रेषयन् अस्मि प्रतिदिनं. तत्र पश्यन्तु, अहमपि सर्वेषां न प्रेरितवान्. किमर्थम् इत्युक्ते मयापि समयम् अवश्यं कुर्वन्तु. ह्यस्तनवाक्यं किमस्ति? प्रह्यस्तन अपरह्यस्तन वदन्तु. Smelling the aroma of the food his mother was cooking, the boy went to the kitchen. Was cooking. अस्य अनुवादः ये न कृतवन्तः इदानीमेव कुर्वन्तु, प्रयत्नं कुर्वन्तु. अत्र बालकः प्रयत्नं करोतु एकवारं. बालकः विभागेन कुर्वन्तु. किचन् वुड् बि पाकशालां गतवान् अगच्छत्. एतस्य वाक्यस्य सुलभः भागः यः अस्ति तस्य भवान् भवती प्रयत्नं करोतु. अत्र उत्तमम्. कीदृशः बालकः? यदा सः गच्छति सः किं कुर्वन् अस्ति? एकस्मिन् एव काले सः जिघ्रति, सः गच्छति च. तस्मिन् प्रसङ्गे कस्य उपयोगं भवति? शत्रन्तानां तस्मिन् प्रयोगे विशेषतया प्रयोगं भवति. एतत्तु वयं जानीमः.
etasya shatranta rupam kim pratyam jigram ka dhatu gra dhatu tasya jigra iti rupam bhavati jigran iti bhavati जिघ्रत इति शत्रुंतु प्रातिपदिकम् जिघ्रत जिघ्र जिघ्रन्ति इति रूपं लट् लकार प्रथम पुरुष बहुवचनान्त रूपं किमस्ति जिघ्रन्ति जिघ्रन्ति एतदस्ति चेत् ततः शत्रुंतु प्रातिपदिकस्य निर्माणं कथं भवितुम् अर्हति अस्माकं का प्रक्रिया एक लघु मार्ग वयं पठितवन्तः बहुवचने ति त्यक्त्वा तीन अन्ति अन्ति त्यक्त्वा लट् लकार प्रथम पुरुष बहुवचनान्त रूपं यत् किमपि अस्ति तत्र अन्ति विहाय अत् स्थापयतु शत्रु प्रत्ययः अस्ति तत्र अनुबन्ध लोपानन्तरं किम् अवशिष्यते इत संन्याम कृत्वा ये अनुबंधा संति तेषां लोपं कृत्वा शत्रु प्रत्यय किं भवति शत्रुं इति अस्ति अत्र किम् अस्ति अनुबंधा शकार अत् ऋकार अनुनासिक स्वर उपदेशे जनुनासिक इत लशकतते बहुत तेन कारणेन एतयोः इत्संज्ञा भवति तदनन्तरं तेषां लोपः भवति किम् अवशिष्यते तथैव किमपि धातुः धातुं गृहीत्वा तस्य बहुवचनान्त लट्लकाररूपं यदि वयं पश्यामः चेत् उदाहरणार्थं पठति अस्ति पठ धातोः बहुवचनान्तरूपं किं पठन्ति अत्र पृथक्तया अन्ति इति प्रत्ययं चिन्तयित्वा यदि वयं तस्य विभजनं करिष्यामः चेत् तत्र द्वे विभागे के स्तः पट् अन्ति तद् स्पष्टम् अन्ति इत्यस्य स्थाने अत् स्थापयामः चेत् शत्रुन्तपदस्य निर्माणं पठत् तस्मात् पठत् इति शत्रुन्तप्रातिपदिकं न तु सुबन्तपदम् सुबन्तपदम् इत्युक्ते तस्य वयं कुत्रापि उपयोगं कुर्मः व्यावहारिकदृष्ट्या पठत् इति प्रातिपदिकम् अस्ति चेत् तस्य प्रथमाविभक्तौ पुल्लिङ्गे कानि रूपाणि पठन् पठन्तौ पठन्तः उत्तमम् अत्र स्मेलिङ्ग् घ्रा धातुः तस्य किं रूपं जिघ्रन्तौ बहुवचनरूपं किं जिघ्रन्ति जिघ्रन्ति उत्तमम् किं नत्वं न भवति अत्र वा अहं दृष्टवान् तस्य चर्चां कुर्मः अनन्तरं अत्र प्रत्यये न भवति तस्य शत्रुन्तरूपं किम् अस्ति प्रातिपदिकं जिघ्र तस्य एकवचन प्रथमाविभक्तिरूपं जिघ्र एतद्रूपं वयं दृष्टवन्तः पूर्वं पश्यन् शृण्वन् सः बालकः कीदृशः अत्र जिघ्रन् बालकः जिघ्रन् इति बालक इत्यस्य विशेषणं शत्रुन्त सुबन्तपदानि प्रायः विशेषणरूपाणि विशेषणानि तदपि वयं जानीमः स्पष्टं जिघ्रन् किं जिघ्रन् गन्धं जिघ्रन् सुगन्धं जिघ्रन् स्पष्टम् सुगन्धं जिघ्रन् एतदपि स्पष्टम् वयम् एतस्य अनुवादं कृतवन्तः एतस्यापि स्पष्टं यदि वयं सोपानेन गच्छामः चेत् ईदृशं प्रक्रिया
अवलम्बयामः सुगन्धं जिग्रन् बालकः पाकशालाम् अगच्छत् सुगन्धं कस्य सुगन्धं भोजनस्य पाकस्य अहं वाट्साप् मध्ये उक्तवान् अस्मिन् स्तरे यावत् शक्यं लिटरल् अनुवादं कुर्वन्तु वस्तुतः शब्दशः शब्दशः अनुवादं कुर्वन्तु प्रायः वयं तथा न कुर्मः यथा यत् अर्थमस्ति तस्य अवगमनं भवेत् तद् अनुसृत्य एव अनुवादं भवेत् परन्तु व्याकरणदृष्ट्या अस्माकं ज्ञानं वर्धेत् इति मत्वा शब्दशः अनुवादमेव कुर्वन्तु भोजनस्य सुगन्धं तदपि अस्माभिः अनुवादितं किम् अवशिष्टः कीदृशं भोजनं मातुः अत्र चिन्तयतु कीदृशं भोजनमस्ति कस्यापि भोजनस्य सुगन्धं वा तत् भोजनं यत् तस्य माता पचन्ति अस्ति स्पष्टं तत् भोजनं यत् तस्य माता पचन्ति अस्ति एतत् सर्वं वयं लिखामः चेत् तत्र वाक्यदीर्घं भवति तत्र भोजनमिति कर्मपदं तत्र क्रिया अपि भवति तत्र कस्य प्रयोगं भवति कर्मणि कर्मणि प्रयोगः भवति कर्मणि अपि तत्र क्रिया अपि भवति तस्मिन् काले एव क्रिया अपि भवति तत्र कीदृशं भोजनम् इत्युक्ते तद् भोजनं यत् तस्य माता पचन्ति अस्ति भोजनस्य विषये यदि चिन्तयामः चेत् किं वक्तुं शक्नुमः भोजनं पच्यमानः पच्यमानं भोजनं तत्र कोऽपि क्लेशः नास्ति तस्मिन् काले अपि पच्यमानम् अस्ति एट् दट् टैम् वास् कुकिङ्ग् तत्र वर्तमानकाले इति न अपेक्षितम् क्रिया वर्तमाना क्रिया अद्य वर्तमाना क्रिया श्वः वर्तमाना क्रिया ह्यः वर्तमाना अपि भवितुम् अर्हति अवगतं वा क्रिया वर्तमाना भवेत् तदेव आवश्यकं पचत् नास्ति वास् कुकिङ्ग् पचत् इति किं रूपं पचत् इति प्रातिपदिकं पचत् इति पच् धातोः पचन्ति इति अपचत् लङ्गुरूपं पचन्ति इति स्त्रीलिङ्गरूपं पचन्ति दीर्घ पचन्ति इति शत्रुन्त सुबन्तपदं तस्य उपयोगं कदा भवितुम् अर्हति माता इत्यस्य विशेषणरूपेण का माता पचन्ति माता परन्तु अत्र अस्माभिः किम् अवधेयं भोजनं विषयः अत्र भोजनस्य अस्ति मातुः विषयः नास्ति सुगन्धं कस्य अस्ति भोजनस्य अस्ति कीदृशं भोजनं पच्यमानं भोजनं स्पष्टं भोजनस्य पच्यमानं भोजनम् अस्ति अत्र तस्य षष्ठी विभक्ति कथं भवितुम् अर्हति भिन्नरूपं तत्र भिन्ना प्रक्रिया अत्र शारच् प्रत्ययस्य का प्रक्रिया एकवारं चिन्तयतु यः धातुः अस्ति तस्य प्रथमं कर्मणि प्रयोगे किं भवति रूपं तत् चिन्तयामः कर्मणि प्रयोगे किं भवति यकारः आगच्छति अनन्तरं ते आगच्छति एतदपि वयं जानीमः प्रयोगविस्तरः वयं पठितवान् पच्यते इति भवति पच्यते इति कर्मणि प्रयोगः तस्य शारजन्तुरूपं किं भवति पच्यमान इति प्रातिपदिकं तस्य नपुंसकलिङ्गे पच्यमानं प्रथमविभक्ति एकवचनरूपं पच्यमानं पच्यमान इति प्रातिपदिकम् एतदपि स्पष्टं पच्यमानं भोजनं पच्यमानस्य भोजनस्य स्पष्टं वा पच्यमानस्य भोजनस्य केन पच्यमानं कर्मणि I don't understand.
was cooking. The food was being cooked. Mother smell of that food. Food was cooking by mother. Step by step, you have to think the food was cooking. Smelling that food, the boy went to the kitchen. Well, that part is okay, but why mother was cooking is not active, it's not kartri. Correct, but our attention is on what? Bhojanasya. Sugandha kasya asti. Bhojanam. Right? And what kind of bhojanam? Was it the food that was cooked yesterday, was to be cooked, brought from outside? The food that was being cooked at that time. That is karmani. And that is Shanajanta also, because there was an ongoing prakriya. Yeah, I didn't get that. First time, that's why I reserved this translation now. Pachyamanam bhojanam, pachyamanasya bhojanasya, shastiya bhakti rupam, visheshana visheshya bhavaha, tadapi spastam. Kaya pachyamanam bhojanam? Matra. Matra. Kasya matra? Balakasya matra. Tasya matra. Atra his astiti tasmat karana tasya matra pachyamanasya bhojanasya sugandham jigran balaka patashala madachati. Oh, astu astu. Yeah, you got active with mother. Aham likitavati matuhu pakasya gandham jigran balaka balaka patashala patava. Pakakriyayaha vishe kimapi nasti. Aduna eva aham avagatavati. Astu astu. Spashtama. एतस्य अवलोकनं करिष्यामः कर्मणि शानजस्य उपयोगं कदा भवति इति. गृहपाठस्य विषये प्रश्नः. दिस् क्षम्यताम् एकवारम् एतस्य वाक्यस्य अनुवादस्य अहम् अवलोकनं न कृतवान् परन्तु सर्वे उत्तरं दृष्ट्वा आत्मनेपदी अन्यस्मिन् पुस्तके वा. No, this same book. I have print out to do the homework. In Pratama Bhavachan, Labante, right? Labadatu, Labate, Labante, Bhavachan. In this exercise, all the many of the Bhavachans don't have na in them. So like... गणम गणानुसृत्य सर्वत्र नकारास्ति इति न. उदाहरणार्थम अदादिगणे ज्योत्यादिगणे दा धातु चिन्तयतु. तत्तु परस्मैपदी धातु ददाति ददति बहुवचने ददति भवति. स्पष्टम्? बट् इन् आत्मनेपदी लैक् देर् आर् सो मेनि आफ् देम्. उदाहरणं दर्शयतु. कस्मिन् प्रश्ने लैक् तनुतो कस्मिन् प्रश्ने अस्ति? 2.1.42 क्रीणीते बहुवचनं क्रीणते नॉट क्रीणन्ते. Same way, janite, bhavachan is janate, not janante. So, na is missing in many of them. Because the form itself is like that. No, no, wait. Tatra, pananiya prakriya anusariniya astiva, bhavatya samipe. Dhatu pata. 40. Nastiva. परन्तु भवतः अवलोकनं तु समीचीनमेव. सर्वत्र नास्ति इति न. भ्वादिगणे स्वादिगणे तुदादिगणे चुरादिगणे तत्र सर्वत्र समानं
प्रक्रिया समानानि रूपाणि दृश्यन्ते प्रायशः प्रथमे चतुर्थे षष्ठे दशमे प्रथमे चतुर्थे षष्ठमे दशमे वादि स्वादि तुदादि चुरादिगणे तत्र प्रक्रिया समानानि समानाः सन्ति तस्यापि शास्त्रीय कारणमस्ति तत्र अंगम इति अस्ति अदन्तम अंगम अस्ति तत्र तस्मात् कारणात् अन्येषु गणेषु प्रायः सर्वत्र भिन्नानि रूपाणि दृश्यन्ते तथापि बहवः धातव एतेषु चतुर्षु गणेषु एव सन्ति तस्मात् कारणात् अस्माकं प्रायशः क्लेशः नास्ति तादृशम् सहस्र प्रायशः उपसहस्र धातव भादिगणे एव सन्ति उपसहस्र धातव अराउंड 1000 भादिगणे एव यस राइट तस्मात् कारणात् अन्येषु गणेषु यद्यपि रूपाणि भिन्नानि सन्ति सर्वत्र तस्य प्रयोगं न दृश्यन्ते तस्मात् कारणात् यत्र कुत्रापि आगच्छति The thing pratyaya is me, right? Gachami, gachava, gachama. Thing is me, vaha. Avaha, amaha. Is it vaha or avaha? Avaha, amaha. Because... Me ityasya purvapi a gachati. So everywhere the a comes in. Not everywhere. At least in most of them. Gachami, gachava, gachama. Amaha, satya, satya. So like in one of the Vyakaran books... They would not mention the A before the me, but they mention after the. But so when that, you that have gets a, into prakriya. So that was confusing. Why they show thing as me, vaha, maha, and then when you do the rupanis, then it is gachami, gachava, gachama. Right. But the pratyaya shown are me, vaha, taha. Correct. In the Vyakaran book. Yes, yes. Because there must be some the reason. Of course, of course. The reason for which. उत्तम पुरुष एकवचन लट्लकार रूपे आकार भवति तस्य सूत्रं भिन्नमस्ति द्विवचने बहुवचने आकार प्रत्ययस्य भागः एव अस्ति भिन्नात् कारणात् भिन्नं रूपं भवति यद्यपि अन्तिम रूपे आकार एव दृश्यते तत्र प्रक्रिया भिन्ना अस्ति तस्मात् द्विवचने बहुवचने प्रत्ययेषु प्रत्यय एव आकारः अस्ति तत् उदाहरणार्थं प्रत्ययानां विषये सूत्राणां अध्ययनं वयं न कृतवन्तः परन्तु अत्र आकार अस्ति इति भवतः अवलोकनं समीचीनं नो नो बट् इट् आई जस्ट् थॉट इफ् इट् इस् सिम्पल् सो मेनी टाइम्स् इट्स् ईजियर् इफ् यु नो द लैक् इफ् यु नो द नत्व रूल् यदि प्रत्ययस्य विषये यदि भवान् स्मरन्ति चेत् तीतः अन्ति सीतः अथ मि आवः आमः इत्येव स्मरन्तु अनन्तरं यदा वयं तत्र प्रक्रियां पठामः पठिष्यामः तदा द्रक्ष्यामः कस्य विषये भुङ्क्ते So one simple way, if you are interested and you want to explore on your own as much as possible, go to astadhyayi.com. There, type in the dhatu, you'll get the table. And on the form, if you click, you'll see the book. That is an amazing website. Astadhyayi. Let's just try this one. It is there in our. I put it in the link in our group. I mean the group. It's in the description. So you can click on it. But word of caution, you might feel a little overwhelmed because you will see like 25 steps in there. And every step is a sutra on its own. So you can get a little overwhelmed, which is okay. Because then getting clarified becomes easier once you get overwhelmed. That's at least my approach.
So, or here you type in, you have to know dhatu though. Yadi bhavanta dhatu rupam jananti che, bhungte iti rupam asti. Kya dhatu tatra? Bhuj. Tasya avagamanam eva avashyakam. Bhungte iti rupam drashtva. If you type that, you will get it. But not always. I know, but it is missing. That's another skill. How to get to the right. But it's missing so many times. It is not giving. So the point is, bhumte iti rupam asti tasya dhatu bhuj asti tatra bhumte iti rupam. I think this is how it is written, but if we break it up, this is what's going on there. अत्र किं भवति मध्ये नुमागमः नकारः आगच्छति अनन्तरं जकारस्य ककारः भवति तस्मात् कारणात् ते तु प्रत्ययः अस्ति परन्तु तस्य प्रक्रिया विषये दीर्घतया पठामः चेत् अनन्तरमेव अस्मात् भाषाप्रवेशस्य समाप्तेः अनन्तरं वयं शत्रुन्त प्रातिपदिकस्य निर्माणस्य विषये यदि पठामः चेत् बहुलाभः प्रथमस्तरे अनन्तरं क्रियापदरूपाणां पठामः वयं किं कृतवन्तः इदानीं शत्रन्तप्रातिपदिकस्य निर्माणस्य लघुमार्गः लघुमार्गं वयं दृष्टवन्तः यदि शास्त्रोक्तरीत्या पठामः चेत् धातुतः शत्रंत प्रातिपदिकं कथं तस्य निर्माणं भवति तस्य पठनम् आवश्यकं धातुतः पट धातु अस्ति चेत् पठत् भवति दद दा धातु अस्ति चेत् ददत् भवति गणानुसृत्य का प्रक्रिया अस्ति यस्मात् कारणात् रूपाणि निष्पद्यन्ते तस्य पठनम् आवश्यकं तत् वयम् अग्रे कर्तुं शक्नुमः एकवारं एतस्य समाप्तिं कृत्वा अनन्तरम् अस्माकं यत्किमपि पुस्तकमस्ति तत्र ये अंशाः अस्माभिः न पठिताः तान् दृष्ट्वा अग्रे सरेम अन्यः प्रश्नः वा अत्र सर्वान् अभ्यासान् करिष्यामः परन्तु एतावत्पर्यन्तं गृहपाठरूपेण सर्वान् अभ्यासान् कृतवन्तः वा किमपि अवशिष्टः अस्ति तत्र एकः प्रश्नः अस्ति पृष्ठसङ्ख्या पञ्चपञ्चाशत् कर्मणि शानच् वा कर्मणि शानच् तत्र षट् वाक्यसङ्ख्या षट् सेवकेन कार्यं क्रियमाणम् अस्ति तत्र कर्मणि भवति वा कर्तरि भवति अत्र कार्यं क्रियमाणम् अस्ति कर्मणि भवति कारणं तत्र तृतीया भवति सेवकेन सो कर्मणि भवति वा अत्र पश्यन्तु क्रियमाणम् इति दत्तमस्ति आम् क्रियमाणं किम् अस्ति सेवकः वा कार्यं कार्यं कर्मणि ओके कर्मणः विषये विशेषणमस्ति चेत् कर्मणि कुर्वाणः सेवकः कुर्वाणः सेवकः कर्तृ कर्तरि कार्यं कुर्वाणः सेवकः अस्ति आम् तत्र कर्तरि तत्र कर्तरि प्रयोगः शत्रुन्त सुबन्तपदानां शत्रुन्तपदानां कर्तरि एव उपयोगं दृश्यते अष्टवाक्यमपि कर्मणि एव कर्मकर्या उह्यमानं भारं भवति तत्र कर्तरि भवति कर्मणि कर्तरि भवति कर्मणि एव यकारः अपि दृश्यते तत्र 11 हालर् कर्मणि 6 and 8 पितामही आदिचैः भक्तैः कर्मणि कर्मणि एव यत्र मान् इत्यस्य पूर्वं यकारः दृश्यते कर्मणि कर्मणि प्रायशः रक्ष्यमाणं रक्षधातुः रक्ष्यते इति कर्मणि प्रयोगः
लटलकार वर्तमान काल उष्यते उहते उह्यते उहते उह्यते उह कस्मिन् गणे अस्ति धातु प्रायः कर्मणि एव भासते वहति इत्यस्य उष्यते आम् कर्मणि एव उष्यमानः शानजन्तुः कर्मणि कर्मणि शानजन्तुः पुस्तके यत् उत्तरं तत् दोषम् अस्ति वा परन्तु एकवारम् अत्र प्रक्रिया का भवति तस्य अवलोकनं करिष्यामः उदाहरणं द्रक्ष्यामात्र एव तस्मात् पूर्वं शानच् प्रत्ययस्य विषये कोऽपि प्रश्नः अस्ति वा आरम्भे शानच् प्रत्ययस्य उपयोगः कदा भवति एकवारं वदतु कर्मणि तु भिन्नविषयः परन्तु शानच् कर्तरि तस्य उपयोगं कदा भवति वर्तमानार्थे आत्मनेपदीधातूनां शानच् प्रत्ययः भवति यथा परस्मैपदीनां शत्रुप्रत्ययः भवति एतत् स्पष्टम् उदाहरणानि अपि अस्ति अत्र वर्ध धातुः वर्धते बालकः वर्धते तत्र बालकः वर्धमानः अस्ति तत्रापि एकः लघु तत्रापि कुत्र लुमागमः कुत्र मुगागमः भवति तत्रापि लघुमार्गः दत्तमस्ति अत्र किमस्ति लघुमार्गः यथा स्त्रीलिङ्गे शत्रुन्त प्रातिपदिकस्य निर्माणे वयं किं दृष्टवन्तः एकवचनं एकवचने एव प्रथमपुरुष एकवचने यदि अकारः अस्ति चेत् पचन्ती भवति नुमागमः भवति नो चेत् नास्ति तुदादिगणे वैकल्प्यम् अस्ति तदपि एकं भिन्नम् अस्ति तथैव अत्रापि शत्रुन्ते स्त्रीलिङ्गे कुत्र नकारः करणीयः कुत्र न करणीयः इति निर्णयार्थं भवन्तः वर्तमानकालक्रियापदस्य प्रथमपुरुष एकवचनस्य रूपे ति प्रत्ययतः पूर्वकः स्वर इति दृष्टवन्तः सर्वे पश्यन्ति वा तत्रैव स्पष्टं वा तथैव शानजन्तरूपे मकारविषये अपि कम्पते वर्धते क्रीणीते इत्यादिषु अन्ते ते दृश्यते तेतः पूर्वं यदि ह्रस्व अकारः अस्ति तर्हि शानजन्तरूपे मकारः ह्रस्वाकारः भिन्नः अन्य कोऽपि स्वरः अस्ति चेत् मकारः न योजनीयः एष एव मार्गः आश्रितः चेत् कुत्रापि दोषः न भवति उदाहरणार्थं कम्पते इत्यत्र तेतः पूर्वं ह्रस्व अकारः तत्र मकारः योजनीयः कम्पमानः वन्दते मन्दमानः स्पष्टमेव क्रीधातुः क्रीणीते इत्यत्र तेतः पूर्वम् ईकारः अस्ति तत्र मकारः न योजनीयः क्रीणानः इति भवति क्रीण् क्रीणानः यत्किमपि तत्र स्वरः अस्ति तान् विहाय आन इति स्थापयामः तथैव भुङ्क्ते तत्र भुञ्जानः भुञ्ज इत्येव चिन्तयामः तत्र भुङ्क्ते शयानः शेते तस्य सन्धिं भूत्वा शयानः भवति तदपि स्पष्टं शेते इत्यस्य शयानः कथं भवत् एकवारं वदतु शेते इति रूपं दत्तमस्ति प्रथमपुरुष एकवचनं तदर्थं शेते इत्युक्ते स्वपिति निद्राति शेते तत्र शानजन्तरूपं कथं निर्माणम् पूर्वं किमस्ति आम् स्पष्टं तस्य पूर्वं आनः
Dhatu shi. Dhatu shi asti. Dhatu tu shi asti, parantu. Atra tasya purva ekam anyat udaharanam uktavan. Kriniyate iti drakshyamah. Kriniyate. Etat tu spashtam. Atmanepadi rupam. Kriya dhatu. Tasyeva. Krinati yatha asti tatayva. Atmanepadi rupe. Kriniyate iti bhavati. Atra api kim bhavati te tasya purvam akara asti va? Nasti. Tat spashtam. Nasti jad vayam kim kurmaha? Krinate. Bhumte. Bunjana. Shete yatra. Shayana. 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 A plus E equal to A. A plus E equal to A. Atra kim bhavati etat tu spashtam. She anaha asti chet. She anaha. Shakarasya anantaram ekarasya kim bhavati echo yava ayava. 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 Yeah. Yeah. Shayana. She anaha. Atra shayana bhavati etat tu spashtam eva. Brahmaha kutra bhavitum arhati yatra. Etasmin prasangi asma vikim krutam. Kreen. Ikara. Anantaram te asti. Spashtam. Atram. E iti padam vihaya. Yad avashishyate. Tatra asmabhi anaha sthapitam. Spashtam. Yes. Atra edhi pashyama jet. Ante tu te asti. Tasmakpuram kahaswara asti. Ikara asti. Tasmakpuram kim asti. Shya asti. Ekarasya lopa bhavati vayatra, na bhavati. Kimat. Tatchintariyam asmati. Spashtam. Atra ekaraha nutanaha agata. Atra ekaraha nutanaha agata. Parantu atra etat dhatoho yat rupam asti. Tam grahitva eva agresare. Atra she iti dhatoho parivartitam rupam asti. Tasmat kala nasti. Juhutyadi gane prayaha brahma bhavet. Tasya. Chinute tasya. Chinute. Chinwana. Vikrana pratyaya nasti. Atrapi vikrana pratyaya kridhato ho shna kriyadi ganasya shna na iti agachati. Lagu marga kaha uktam asti atra shyanajant pratipadikasya nirmana arte. Just to say, use the bhavachan, prathama bhavachan. Asti va? Putra dattam asti atra. Page 42.
In the middle of the page. Vartamana kalasya prathama purusha bahuvachana rupam drastam chet uhanam sulabham. Tatra anantaram. That's why I got lost that bahuvachan. Asman for the bahuvachan, you find differences in all those listed dhatus. Asmami yatra kim karaniyam. Yathavayam shatrant strilinga pratipadika nirmana samaye asmavi kim kratam numagamaha vana ityasya vishye eva prathama purusha ekavachana rupasya avalokanam spashtam numagama bhavati vana ityasya vishye eva parantu shatrant pratipadikasya nirmanam yada karishyamaha tada bahuvachana rupam grahitva tatra anti ityasya sthane at sthapayitva pratipadikasya nirmanam tadanantaram stri pratipadikasya nirmanam yada bhavati tatra vishaya numagama asti vana iti vishaya udeti tasmin vishaye tasya nirnayartham ekavachana rupasya avalokanam. Spashtam? Tatra kopi brahmana bhavet. Is there any case where there is a mismatch? If there is no numagamaha there in the pratipadikam for Sri Vera or vice versa? Is there any mismatch case like that? There can always be in Sanskritam, but let's go with the mainstream examples first. Punarekvaram vadami va spashtam sarvam? Ekvaram vadami va? Sopanadvayam. Prathamam sopanam kim asti? Prathamam chintayatu pullinge napunsakalinge cha shatrant pratipadikam nirmanam katham bhavati iti chintanam. Tatra sopanam laghumarga kim asti asmakam? Bahu latlakara prathama purusha bahuvachana rupam drashtva anti iti pratyam vihaya tasya sthane at yojayitva shatranta pratipadikasya nirmana tat eva pratipadika rupam pullinge napunsakalinge cha etat paryantam spashta anantaram prashna udayati agachitam anantaram prashna udayati strilinge kim bhavati iti spashta strilinge rupani katham nirmiyamaha tatra yatkimapi pratipadikam asti pullinge tatra e sthapayama dirghai sthapayama e kara sthapayama parantu kutrachit nakara agachati kutrachit nakara na agachati tadapi spashtam pat dhatoh prathamam sopanam kim pratham purusha patanti lakar rupam bahuvachana rupam patanti drashtva patat shatrant shatrant iti dikha shatrant rupam kim bhavati patat iti bhavati spashtam saha eva pratipadikam pullinge napunsakalinge cha anantaram strilinge pullinge napunsakalinge cha anantaram strilinge shatrant rupam patat grahitva patat tatra ikara sthapayama ekah anantaram numagah bhavati vana atra etasya nirnaya spashtam etasya nirnaya kasya adharena bhavati ekavachana rupena lat lakara prathama purusha ekavachana rupam drakshama kim bhavati ekavachana rupam patati atra asmabhi kim avadheyam ti ityasya purvam akara asti va na iti asti asti va na iti prashna asti chet na yojaniya nasti chet na yojaniya spashtam tadapi tatra api kutrachit visheshaha santi tudadi gane vaikalpena tathaiva adadi gane chaturdasha
धातवः सन्ति तत्रापि वैकल्प्यं भवति आकारान्त धातवः अदादिगणे सो विशेषः तान् विहाय सर्वत्र प्रायशः एषा प्रक्रिया एतानि सोपानानि शत्रुन्त विषये तत्र कोऽपि क्लेशः अकारः अस्ति चेत् नकारः मध्ये अस्ति भवान् वदति किमर्थं दीर्घ ईकारः अत्र अस्ति दीर्घ ईकारत्वं स्त्रीत्वं स्त्रीत्वम् अस्तु अस्तु तत्र घी इति प्राथमिकमस्ति आमां स्त्रीत्वं भवति सुन्दरः सुन्दरी अस्तु अस्तु तथैव स्पष्टं वा आ न नास्ति आ नास्ति स्त्रीत्वं स्त्रीत्वम् इति दीर्घप्रकरणमस्ति स्त्रीलिङ्गे सर्वदा दीर्घमेव स्त्रीलिङ्गे सर्वदा दीर्घमेव दीर्घयी अस्ति तथैव कुत्रापि आ स्त्रीलिङ्गे द्वयरूपे अपि अस्ति आ अथवा दीर्घयीकार वक्तुं शक्नोमि परन्तु तस्य अध्ययनम् अधुना मास्तु अधुना अत्र अस्माभिः किम् अवधेयं स्त्रीप्रातिपदिकनिर्माणप्रसङ्गे अत्र नुमागमः नकारस्य आगमः कदा भवति एतस्य निर्धारणं नट्लकार प्रथमपुरुष एकवचनरूपं दृष्ट्वा तत्र ति इत्यस्य पूर्वम् अकार अस्ति वा न अस्ति चेत् नुमागमः नास्ति चेत् न आगच्छति एतत् स्पष्टं शारजन्तरूपे किं भवति प्रक्रिया तादृशी एव प्रक्रिया कीदृशी यथा स्त्रीशत्रुन्तप्रातिपदिकनिर्माणे या प्रक्रिया तादृशी एव तत्र भेदः कः भवति प्रथमं किं भवति शारजन्तुरूपं कथं निर्मयामः ते पूर्वं अस्ति वा बहुवचनरूपं दृष्ट्वा तत्रापि अन्ते इत्यस्य स्थाने आन स्थापयति अत्र उदाहरणानि दत्तानि वर्धते इति उदाहरणं वर्धधातुः तत्र किं भवति बहुवचने वर्धन्ते इति रूपं अत्र अस्माभिः किं कृतम् अन्ते इत्यस्य स्थाने आनः आनः आन इति प्रातिपदिकं तस्य आनः आनम् आनम् एतानि रूपाणि आन अत्र वर्ध अन्ते मकार आगच्छति वा न मुक् आगम मुगामुगम तस्य निर्णयः अस्माभिः करणीयः तत्रापि ईदृशा एव ईदृशी एव प्रक्रिया लघुमार्गः ईदृशः एव लघुमार्गः तत्रापि प्रथमपुरुष लट्लकार एकनिरूपं किमस्ति वर्धते तत्रापि ते इत्यस्य पूर्वमकारः अस्ति वा नास्ति अस्ति चेत् मकारस्य स्थापनं किं भवति रूपं वर्धमान तस्यैव वर्धमाना आकारात् स्थापनीयं नपुंसकलिङ्गे मुगामगः अमुगामगः बद्धमानः अम् आगच्छति तत्र यथा भवती वदति तत्र अम् आगच्छति इम् नास्ति अम् यत्र अन्ते इत्यस्य न अन्ते इत्यस्य एव आन सम्यक् परन्तु इम् नास्ति अम् अस्ति अत्र अ अस्ति यथा भवती वदति अकार यत्र अस्ति तस्य अमस्ति परन्तु तस्य आगमौ तु मकारस्य एव तस्मात् कारणात् अ इति अस्ति सः भिन्नविषयः अतः स्त्रीलिङ्गे वर्धमाना वा वर्धमाना वर्धमान इति प्रातिपदिकं तस्य पुल्लिङ्गे वर्धमानः वर्धमाना वर्धमानम् इति तादृशानि रूपाणि तत्र तु क्लेशः किमपि नास्ति स्पष्टम् तत्र वयं किं दृष्टवन्तः यत्र अकारः नास्ति तेषाम् उदाहरणानि पुनरेकवारं भुङ्क्ते सूक्ष्मतया पश्यन्तु भुङ्क्ते इति एकमस्ति क्रीणीति इति अस्ति अत्र तत्र बहुवचनरूपं किमस्ति
Kriyatasya. Krinate. Krinante. No, Krinate. Krinate. Krinante. Krinante. Huh? Anantaram, ek vachana rupam? Krinite. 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 Krinate eva, krinate eva, krinante nasti. Krinante. Ekvaram pashyantu gopi. Krinate eva. Atru tu dattam nasti. Krinate eva. Krinite krinate bahuvachanam. Krinate eva bahuvachanam. Atrapi te ityasya purvam. Yat kimapi asti. Te bhavetva ante bhavet. Tasya purvam kim asti. Akaraha asti. Bahuvachane na. Oh, bahuvachane. Ek. Atra kri na. Krinanah. Krinanantaram. Anah. Mugamah na bhavati. Krinanah. First one. Pulling it. Atra ante iti drashyamah, vathe iti drashyamah. Yat kimapi asti. Pratyaya yat kimapi asti. Pratyaya vihaya kimapi asti che. Tadeva vihaya. Tateva shatranta rupyapi. Dadati tatra na nakarana. Bahuvachana pratyaya yat kimapi bhavet. Spashtam. Annyam udharanam tatra dhadatoho. Kim bhavati? Ekvaram rupani vadantu dhadatoho. Parasmaipadi. Dadati. No, no, no. Asakshamitam atmanipadi. Dadati. Asti va? Ashtadhyaya. Tandrasvaya va? Dadati. Dadati. Samaya samapta. Dadati. Atmanipadi. Dhatte. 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 Dadati. Dadati. Atmanipadi latlakar dhatte. Pratama purushe ekavachana. Dhatu paathe. Avadatu ekvaram. Dhatte. Dadhate. Dadhate. Dhatte. Dadhate. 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 Dadati. Idrasham va? Spashtam? Yatra eva avadhyam va? Atra dadati drashtvam tasya puram kim asti dad. Dat grihitva tasmat anantaram. Ana iti agashati. Dadana. Atra numagama bhavati va, mugagama bhavati va na iti prashna. Atra dhatte atra asti va? Te ityasya purvam? Takara asti. Takara asti. Akara nasti. Tasmat karana tatra dadana. Spashtam? Etayoho dvayoho api avalokanam avashyakam. Esha vishayah. Etam drishtva eva etasya nirmanam na kartum shaknumah. Yatha strilinga shatranta pratipadikasya nirmana prasange bahuvachana rupasya tathaiva ekavachana rupasya avalokanam avashyakam. Tathaiva atrapi. Spashtam? Sasyeva ekvaram sukshmataya pashyantu. Grahapada rupena praya sarvam pratam tathaiva asmakam pustake ye abhyasa santi tanapi krutvantam. Bhasha praveshe. Tasya na kratam va? Tat karaniyate. Tatrapi shatranta shalaja vishaye adhyaya dvayam stah. Tatra ye abhyasa santi tan kurvanta asmin saptahe. Agrime saptahe punarekvaram yasya avalokanam krutva. Agrime saptahe kaksha asti va? Kaksha asti atra. DVHS madhe nasti parantu atra tu asti. Oh, atra asti va. Asti atra kaksha. Asti asti. Dhivyamashan madhe kakshaha bhavandi. Tariyama. Om Purnamadam Purnamidam Purnat Purnamudachyate Purnasya Purnamadaya Purnameva Vashishyate. Om Shanti Shanti Shanti. Hari Om Shri Gurubhyo Namaha. Hari Om.